मूकपञ्चशती मन्दस्मितशतकं 1 to 10. बध्नीमो वयमञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां कन्दर्पागमतन्त्रमूलपुरवे कल्याणकेली भुवे कामाक्ष्या घनसारपुञ्जरजसे कामदृहच्चक्षुषां मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे स्त्रीचे नवमल्लिकासुमनसां नासाग्रमुक्तामणेः आचार्याय मृणालकाण्डमघसां नैसर्गिकाय द्विषे स्वर्धुन्द्यासहयुध्वनि हिमरुचेः अर्धर्सनाध्यासिने कामाक्ष्याः स्मितमञ्जरी धवलिमम् अद्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीमतितराम् अल्पीयसीं कुर्वती दौर्भाग्योदयमेव संविदधति दौषाकरीणां द्विषां क्षुल्लानीव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति कामाक्ष्या मृदुलस्मितांशुलगरी कामप्रसूरस्तु मे। यापीनस्तनमण्डलोपरिलसत् कर्पूरलेपायते या नीलेक्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते कामाक्ष्याः शिशिरीकरोतु हृदयं सा मे स्मितप्राकरी। येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतश्वेति मां येषां सन्ततमारुरुक्षति तुलां कक्ष्यां शरच्चन्द्रमा येषामिच्छति कम्बुरप्यसुलभाम् अन्तेव सत्प्रक्रिया कामाक्ष्या ममतां हरन्तु मम ते हासद्विषामङ्कुराः आशासीमसु सन्ततं विदधति नैषा करीं व्याक्रियां काशानामभिमानभङ्गकलनां कौशल्यमाबिभ्रति ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मष क्लेशापायकरी चकास्ति लहरी मन्दस्मितज्योतिषाम् आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं कन्दर्पस्य विभोर्जगत्त्रयजय प्राकट्यमुद्रानिधेः यस्याश्चामरचातुरीं कलयते रश्मिच्छठा चञ्चला सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते। शम्भोर्या परिरम्भसम्भ्रमविदौ नैर्मल्यसीमानिधिः गैर्वाणीव तरङ्गिणी कृतमृदुं स्यन्दां कलिन्तात्मजां कल्माषी कुरुते कलङ्कसुषमां कण्ठस्थली चुम्बिनीं कामाक्ष्याः स्मितकन्दली भवतु नः कल्याणसन्दोहिनी। जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषी सन्ततं गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी लब्धुं विस्मयनीयतामिव हरं रागाकुलं कुर्वती मञ्जुस्ते स्मितमञ्जरी भवभयं मथ्नातु कामाक्षि मे। श्वेतापि प्रकटं निशाकररुचां मालिन्यमातन्वती सीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ती सता स्वाभाव्यादधराश्रितापि नमताम् उच्चैर्दिशन्ति गतिं कामाक्षि स्फुटमन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा।